स्वामी चिन्मयानन्दाः पारिपूर्णं भगवत्पादानां उपदेश विषये स्वं समर्प्य न केवलं समर्प्य अनन्तरं तम् उपदेशं भगवद्गीताद्वारा समग्रे देशे न केवलं देशे विदेशेष्वपि तद्विषये जनानां जागृतिमुत्पादितवन्तः तेन सह भगवद्गीतायां भगवत्पादाः किम् उक्तवन्तः इति विषयं जनानुकूलं दृष्ट्वा तया एव भाषया सर्वत्र बोधनं कृत्वा अनन्तरं निरन्तरम् एतत् अग्रेपि प्रचलतु इत्यत्र चिन्मया मिशन् द्वारा सन्यासिनां शिष्याणां सन्यासिनां द्वारापि महत्कार्यं कृतम् इत्यत्र न सन्देहः। स्वयं सरलरूपेण आसन् चिन्मयानन्दः। अहमपि चिन्मयानन्दानां भाषणं किञ्चित् श्रुतवान् पौराश्रमे। तेषामेव शैली असदृशशैली तादृशानां हस्तादारब्धं यद् चिन्मया मिशन्। इदानीं तु विश्वे भारते सर्वत्र शाखाः सन्ति, न केवलं शाखाः सन्ति, सर्वासु शाखासु तदेव कार्यं निरन्तरं ज्ञानयज्ञरूपेण सप्ताहरूपेण सर्वत्र कुर्वन्ति। प्रातःकाले प्रकरणग्रन्थं स्वीकृत्य बोधयन्ति जनान्। बहु समीचीनतया कार्यं प्रचलति, वयं सर्वे सन्तुष्टाः। अद्य तु गमनमार्गे भगवत्पादानां मातृगृहदर्शनं इदानीं सञ्जातम्। एतदपि मम तु अत्यन्तं सन्तोषाय। कारणद्वयमस्ति, मया एतावत्पर्यन्तं मातृगृहं न दृष्टम्, केवलं कालटी आगत्य रतः प्रतिनिवृत्तः। अद्य तु मातृगृहमपि अहं दृष्टवान् इति तु सन्तोषाय। द्वितीयं तु तद् मातृगृहं यः कोऽपि आगच्छति चेदपि द्रष्टुं योग्यं यथा स्यात् तथा इदानीं रक्षितवन्तः चिन्मया मिशन् द्वारा स्वामिनः इति अत्यन्तं सन्तोषस्य विषयः। इदानीम् अहं सर्वत्र वक्तुं शक्नोमि, एकवारं गत्वा आगच्छन्तु भवन्तः, पश्यन्तु इति। तावान् सन्तोषः मम जातः।